नमो नमः मित्राणि, वर्गेऽस्मिन् केवलं पुराणानां वस्तुनिष्ठप्रश्नोत्तराणाम् आवृत्ति करिष्यामः। अन्यवर्गे यथा पूर्वं भवति तथा सम्पूर्णव्याख्या आलोचनाश्च भविष्यति। तर्हि आगच्छन्तु। सर्वे जानन्ति एव पुराणस्य पञ्चलक्षणविषये सर्गश्च प्रतिसर्गश्च वंशमनान्तराणिश्च वंशानुचरितं चैव पुराणं पञ्चलक्षणं। तथैव पुराणस्य संख्याविषये अपि एकः श्लोकः विद्यते। मदयं भदयं व्रत्रयं व चतुष्टयम् अनापलिङ्गकिष्कानि पुराणानि प्रचक्ष्यते। तर्हि आगच्छन्तु। केवलम् अद्य वर्गेऽस्मिन् प्रश्नोत्तराणाम् आवृत्ति करिष्यामः। पश्यन्तु, पुराणानां संख्या कियती? 18। कति उपपुराणानि कानि च तानि? 18 उपपुराणानि तानि सन्ति। सनत्कुमार, नरसिंह, नंद, शिवधर्म, दुर्वासरः, नारदीय, कपिल, वामन, उशनस, मानव, वरुणः, कलिः, महेश्वर, शाम्ब, सौर, पराशर, मारीचः, भार्गवश्च। एतानि उपपुराणानि सन्ति। वो चतुष्टयं किम्? वो चतुष्टयं वामनपुराणं, वराहपुराणं, विष्णुपुराणं, वायुपुराणंश्च। वो चतुष्टयं। तथैव मोदयं। मोदयं नाम मोदयं मत्स्यपुराणं, मार्कण्डेयपुराणश्च। भोदयं। भोदयम् इत्युक्ते भविष्यपुराणं, भागवतपुराणं। व्रत्रयम् इत्युक्ते ब्रह्माण्डपुराणं, ब्रह्मपुराणं, ब्रह्मवैवर्तपुराणम्। ओ एकं किम्? ओ इत्युक्ते अग्निपुराणं। न एकं किम्? न इत्युक्ते नारदपुराणम्। अनापलिङ्गकिष्कानि। तथैव पश्यन्तु, आवृत्ति करणीयं। पो एकं किम्? पो नाम पद्मपुराणं। ली नाम लिंगपुराणं। गो नाम गरुडपुराणं। कु एकं किम्? कु नाम कूर्मपुराणं। स्क एकं किम्? स्क स्कन्दपुराणम्। अग्रे गच्छामः। सर्वे अपि पश्यन्तु, स्पष्टतया उच्चारणं कुर्वन्तु, मनसि अपि स्थापयन्तु। सर्वशास्त्राणां प्रथमं ब्राह्मणं किं स्मृतं? सर्वशास्त्राणां प्रथमं ब्रह्मणः किं स्मृतं? पुराणं। 12 स्कन्धा कस्मिन् पुराणे सन्ति? 12 स्कन्धा श्रीमद्भगवत्पुराणे सन्ति। कस्मिन् पुराणे ब्रह्म, वैष्णव, शैव, सौर, प्रतिसर्ग इति पंचपर्वाणि सन्ति? कस्मिन् पुराणे ब्रह्म, वैष्णव, शैव, सौर, प्रतिसर्ग इति पंचपर्वाणि सन्ति? भविष्यपुराणे ब्रह्म,
प्रकृति गणेश श्रीकृष्ण जन्म खण्डश्च इति चत्वारः खण्डाः कस्य पुराणस्य सन्ति? ब्रह्मवैवर्त पुराणस्य एते खण्डाः सन्ति। ब्रह्म, प्रकृति, गणेश, श्रीकृष्ण जन्म खण्ड। अष्टादश प्रश्नः अस्ति। सृष्टि कतिविधा कास्ता? सृष्टि चतुर्विधा। प्राकृतिकी, ब्राह्मी, मानसी, मौथिनी सृष्टि। सृष्टि कतिविधा? चतुर्विधा सृष्टि। प्राकृतिकी, ब्राह्मी, मानसी, मैथुनी सृष्टि। तथैव ऊनविंशति प्रश्नः। प्रलय कतिविध इति विष्णुपुराणं निर्दिशति? प्रलय कतिविध इति विष्णुपुराणं निर्दिशति? प्रलय चतुर्विध। प्रलय चतुर्विध। नित्य, नैमित्तिक, प्राकृतिक, आत्यंतिकश्च। प्रलय चतुर्विध यथा नित्य, नैमित्तिक, प्राकृतः, आत्यंतिकश्च। तथैव भक्तिः कतिधा? भक्तिः कतिधा भवति? नवधा भक्ति। नवधा भक्ति। ऋषीणां सप्तभेदा के? ऋषीणां सप्तभेदा के? ब्रह्मर्षि, देवर्षि, महर्षि, परमहर्षि, कांडर्षि, श्रुतर्षि, राजर्षि च। ऋषीणां सप्तभेदाः ब्रह्मर्षि, देवर्षि, महर्षि, परमर्षि, कांडर्षि, श्रुतर्षि, राजर्षि च। कालमाधवः इति कस्य शास्त्रस्य ग्रन्थः? कालमाधवः इति कस्य शास्त्रस्य ग्रन्थः? धर्मशास्त्रस्य कालमाधवग्रन्थः। श्रीमद्भगवद्गीतायाः अनुसारं बुद्धे परतः कः? श्रीमद्भगवद्गीतायाः अनुसारं बुद्धे परतः आत्मा। भगवद्गीतायां श्लोकसंख्या कति? 700। भगवद्गीतायां श्लोकसंख्या कति? 700। महाभारतस्य कस्मिन् पर्वणि भगवद्गीता अस्ति? महाभारतस्य कस्मिन् पर्वणि भगवद्गीता अस्ति? भीष्मपर्वणि महाभारतस्य भगवद्गीता अस्ति। वैजयन्ती कोशग्रन्थस्य अपरं प्रसिद्धं नाम किम् अस्ति? वैजयन्ती कोशग्रन्थस्य अपरं प्रसिद्धं नाम किम्? यादवकशः। यादवकशः। अमरकशस्य अपरं नाम किम्? अमरकशस्य अपरं नाम किम्? नामलिङ्गानुशासनम्। नामलिङ्गानुशासनम् अमरकशस्य अपरं नाममस्ति। विष्णुसहस्रस्तोत्रं कुत्र वर्तते?
विष्णुसहस्रनामस्तोत्रं महाभारते वर्तते। व्यासस्य पितामहः कः? व्यासस्य पितामहः शक्तिः। परोपकारो पुण्याय पापाय परपीडनमिति कस्य वचनं द्वयम्? परोपकारो पुण्याय पापाय परपीडनम् इति कस्य वचनद्वयम्? व्यासस्य। प्रस्थानत्रयम् इति प्रसिद्धे ग्रन्थे कोऽयं ग्रन्थः न अन्तर्भवति? प्रस्थानत्रयम् इति प्रसिद्धग्रन्थोऽयं न अन्तर्भवति। श्रीमद्भगवद्गीता श्रीमद्भागवतम्। प्रश्न पुराणेषु लक्ष्मी कतिभिः नामाभिः वर्णिता? पुराणेषु लक्ष्मी कतिभिः नामाभिः वर्णिता? 8 नामाभिः लक्ष्मी पुराणेषु वर्णिता। भगवतः विष्णुः कति अवताराः प्रसिद्धा? भगवता विष्णुः 10 अवताराः प्रसिद्धा। मत्स्य अवतारे भगवान विष्णु कं राक्षसम् उतवान् मारितवान्? हयग्रीवम्। भगवान विष्णु कच्छपरूपं धृत्वा काम अचलम् उत्थापितवान्? भगवान विष्णु कच्छपरूपं धृत्वा काम अचलम् उत्थापितवान्? मंदराचलम्। समुद्रमंथनात् कः मणिः उद्गतः? समुद्रमंथनात् कः मणिः उद्गतः? कौस्तुभमणिः। समुद्रमंथनात् उद्गतस्य अश्वस्य किं नाम? समुद्रमंथनात् उद्गतस्य अश्वस्य किं नाम? उचैश्रवः। जले निमग्नां पृथिवीम् उद्धर्तुं भगवान विष्णुः कम् अवतारम् अजृजत्? जले निमग्नानां पृथिवीम् उद्धर्तुं भगवान विष्णुः कम् अवतारम् अजृजत्? वराह अवतारम्। वराह अवतारे भगवान विष्णु कम अहन? वराह अवतारे भगवान विष्णु कम अहन? हिरण्याख्यम। हिरण्याख्यम। स्तंभम अध्यात् कयं भगवान प्रकट अभूत्? स्तंभम अध्यात् कयं भगवान प्रकट अभूत्? नृसिंह। रेणुका जमदग्नः ऋषिदंपत्योः पुत्रः कः? परशुरामः। रेणुका जमदग्नः ऋषिदंपत्योः पुत्र कः? परशुरामः। जमदग्न्यः। रेणुका जमदग्न्यः ऋषिदंपत्योः पुत्रः परशुरामः।
इंद्रस्य वाहनं किं तस्य नाम च किम्। इंद्रस्य वाहनं किं तस्य नाम च किम्। इंद्रस्य वाहनं गजः तस्य नाम ऐरावतः। नळकुबेरः कस्य पुत्रः। नळकुबेरः कस्य पुत्रः। कुबेरस्य। ओळकापुरी कस्य राजधानी। कुबेरस्य राजधानी आसीत्। जमधर्मराजस्य पितरौ कौ। जमधर्मराजस्य पितरौ कौ संज्ञासूर्यौ। जीवानां शुभाशुभकर्मण उरङ्कनं कः करति। जीवानां शुभाशुभकर्मणः उरङ्कनं कः करति। चित्रगुप्तः। देवचिकित्सकौ सूर्यपुत्रौ कौ। देवचिकित्सकौ सूर्यपुत्रौ कौ अश्विनी कुमारौ। देवसेनापति स्कंदपुराण उपदेष्टाश्च कः। देवसेनापतिः स्कंदपुराण उपदेष्टाश्च कः। कार्तिकेय देवसेनापति अपि स्कंदपुराणस्य उपदेष्टाश्च। शाल्वदेशस्य राज्ञः सत्यवतः पत्निकाः। शाल्वदेवस्य राज्ञः सत्यवतः पत्निका सावित्री। सत्यवान् कस्य पुत्रः। दिमोश्चेनस्य सत्यवानः पुत्रः। जमराजं प्रसाद्य सौपत्युं प्राणान् कः पुनः प्राप्तवती। जमराजं प्रसाद्य सौपत्युः प्राणान् का पुनः प्राप्तवती सावित्री। कयं महर्षि यः ब्रह्मा विष्णु महेश्वराणां चरित्रं परीक्षितं गतः। कयं महर्षि जः ब्रह्मा विष्णु महेश्वराणां चरित्रं परीक्षितं गतः। भृगु महर्षि। प्रसीद त्रिशंकुः पुत्रः कः। प्रसीद त्रिशंकुः पुत्रः कः। हरिश्चंद्रः। कुंभयनी कुंभजन्मा घटोद्भव कलशयिनी इति कं कथयन्ति। कुंभयनी कुंभजन्मा घटोद्भव कलशयिनी इति कं कथयन्ति। अगस्त्यो महामुनिं कुंभयनी कुंभजन्मा घटोद्भव कलशयिनी इति कथयन्ति। विदर्भ राजपुत्री अगस्त्यमुनेश्च पत्निका। विदर्भ राजपुत्री अगस्त्यमुनेश्च पत्निका लोपामुद्रा। दमदान्त दमन इति त्रयो कस्या भ्रातरः। दम दान्त दमन इति त्रयोः कस्याः भ्रातरः।
दमयन्त्या दमयन्ती पत्नी तेन प्राप्तुं कः देवः नलं दूतरूपेण विदर्भदेशं प्रेषितवन्तः। दमयन्ती पत्नी तेन प्राप्तुं के देवाः नलं दूतरूपेण विदर्भदेशं प्रेषितवन्तः। इंद्रः वरुणः यमः अग्निति चत्वारः देवाः दमयन्तीं पत्नीतेन प्राप्तुं नलं दूतरूपेण विदर्भदेशं प्रेषितवन्तः। इंद्र वरुण यमः अग्नि। श्रीमद्भगवद्गीतायाः 11 अध्यायस्य नाम किं? श्रीमद्भगवद्गीतायाः 11 अध्यायस्य नाम किं? विश्वरूपदर्शनजगः। शर्मिष्ठा कस्य पुत्री? वृषपर्वणः। कार्तिवीर्यः कस्य देशस्य राजा बभूव? कार्तिवीर्यः कस्य देशस्य राजा बभूव? हयो देशस्य। कार्तिवीर्यः हयो देशस्य राजा बभूव। कार्तिवीर्यम् अर्जुनं कः अहनत्? कार्तिवीर्यम् अर्जुनं कः अहनत्? परशुरामः। कोऽयं सूर्यवंशीयो राजा येन 60,000 पुत्रा उत्पादिता? कोऽयं सूर्यवंशीयो राजा येन 60,000 पुत्रा उत्पादिता? सगरः। कोऽयं प्रयत्नः सगरस्य प्रोपत्र नाम्नः अद्यापि प्रसीदः? कोऽयं प्रयत्नः सगरस्य प्रपौत्र नाम्ना अद्यापि प्रसीदः? भगीरथ प्रयत्नः। रेणुका कस्य माता आसीत्? रेणुका परशुरामस्य माता आसीत्। यतोऽद्भुदय निःश्रेयसिद्धिः स धर्म। यतोः अद्भुदयो निःश्रेयसिद्धिः स धर्म इति पंक्तिरियं कुत्र लभ्यते? वैशेषिकसूत्रसारे। काम्यानां कर्मणां न्यासं संन्यासं कवयो विदु। काम्यानां कर्मणां न्यास संन्यास कवयो विदु इति श्लोकवाक्यं केन कथितं? भगवता श्रीकृष्णेन। आचार्यो स्ववादानुगुणं यजनम्। आचार्यो स्ववादानुगुणं यजनम्। अद्वैतवाद शंकराचार्य, विशिष्टद्वैतवाद रामानुज, द्वैतवाद माधवाचार्य, दैत्यवाद निम्बाकाचार्य, शुद्धदैत्यवाद वल्लभाचार्य। स कनिष्ठांगुल्याः भगवान् श्रीकृष्ण कं पर्वतम् उद्धृतवान्? स कनिष्ठ अंगुल्याः भगवान् श्रीकृष्ण कं पर्वतम् उद्धृतवान्? गोवर्धन पर्वतम्। अहिंसाया अवतारकः। अहिंसायाः अवतारः बुद्धः। धर्मशास्त्रेषु भगवतः विष्णुः दशमावतारः कः वर्णितः? धर्मशास्त्रेषु भगवतः विष्णुः दशमावतारः कः वर्णितः? कल्की अवतारः। विश्वामित्रस्य तपस्याभंगं का कृतवती? विश्वामित्रस्य तपस्याभंगं का कृतवती? मेनका।
समुद्रमन्थनात् परं विष्णुः किं रूपं धृत्वा अमृतं पायितवान्? समुद्रमन्थनात् परं विष्णुः किं रूपं धृत्वा अमृतं पायितवान्? मोहिनी रूपं। भगवतः कृष्णस्य मातुः नाम किं? भगवतः श्रीकृष्णस्य मातुः नाम देवकी। सूर्यदेव कतिभिः नामाभिः पूज्यते? अष्टाधिक एकशतं नामाभिः। विष्णु कति नामाभिः प्रसिद्धानि? एकसहस्रं, 1000। हस्तस्य भूषणं किं? हस्तस्य भूषणं दानं। केन शुद्धि? स्नानेन शुद्धि। केन तृप्ति? भजनेन तृप्ति। केन मुक्ति? मुक्ति केन? ज्ञानेन मुक्ति। परोपकाराय के फलन्ति? परोपकाराय वृक्षाः फलन्ति। कानि अष्टगन्धानि? कानि अष्टगन्धानि? पश्यन्तु, अगर, तगर, चंदनम, कस्तूरी, रक्तचंदनम, कुंकुमम, देवदारु, केसरः। अगर, तगर, चंदनम, कस्तूरी, रक्तचंदनम, कुंकुमः, देवदारुः, केसरः। के सप्तऋषयः? के सप्तऋषयः? मारीचा, अंगिरा, अत्रि, प्लूत्य, पुलह, क्रतुः, वसिष्ठ। का अष्टसिद्धयः सन्ति? का अष्टसिद्धयः सन्ति? अणिमा, महिमा, गरिमा, लघिमा, प्राप्ति, प्राकाम्य, ईशित्वो, वशित्वो। एतावत्पर्यन्तं भवतु अद्य। आवृत्ति कथमासीत्, अग्रे करणीयं वा न करणीयम् अवश्यमेव कमेंट माध्यमेन सूचयन्तु। यदि इच्छन्ति चेत् आवृत्ति अपि केवलं श्रवणार्थं, श्रवणेन अस्माकं स्मरणं शीघ्रमेव भवति। यदि वयं प्रतिदिनं शृण्मः चेत् अस्माकम् एव स्मरणशक्ति वृद्धिर्भवति। तथैव सहजतया वयमपि स्मरणं कर्तुं पारयामः। अस्तु, यदि उत्तमम् अनुभवन्ति लाइक कुर्वन्तु, मित्राणां सकाशात् अपि प्रेषयन्तु। अग्रे इतरम् अंशं एतादृशमेव आवृत्तिं करिष्यामः। अस्तु, जयतु संस्कृतं, जयतु भारतं, वन्दे संस्कृतमातरं, जय जगन्नाथ।